द्रष्टाध्यायी पाठः ध्यानम् ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तास्तुतमहरगणैर्व्याघ्रकृतिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम् हरिः ॐ मां गणानान्वा गणपतिगुं हवामहे प्रियाणान्वा प्रियपतिगुं हवामहे निधीनान्वा निधिपतिगुं हवामहे वसो मम अहमजानि गर्भधमा त्वमजासि गर्भधम्मा गायत्री त्रिष्टुभ्यगत्यानिष्टुपङ्क्त्या सह बृहद्विष्णुया ककुसोचेभिः सम्यं तुत्वा द्विपदायाश्च तुक्पदा त्रिपदायाश्च खड्पदाः विच्छन्दायाश्च सच्छन्दाः सूचेभिः सम्यं तुत्वा सह स्तोमाः सह छन्दस आवृतः सह प्रमारिकयः सप्तदेव्याः पूर्वेखां बन्धामनुदृश्य धीरा अन्वालेभिरेरद्यो नरस्मिन्न जजाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो जदने गृह्णवन्ति विदधे कुदीराः जलपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यज्ञानमुत चेतो दृश्य ज्योतिरन्तरमृतं प्रजासो यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजयो कुङ्के यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिन् शिवगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिरस्वानिव जन्मानुख्याने नीयते भेषुभिर्वाजिन इव यत्प्रतिष्ठं जदजिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपादः स्वभूमिभुं सर्वतस्मृतवात्यतिष्ठदशाङ्गुलं पुरुष एवेदग्भुं सर्वं जलभूतं यक्षभाव्यं उतामृतत्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो जायाश्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयत्पुरुषः पादोसेह भवत्पुनः ततो व्यग्वन् व्यग्रामशासनानसने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अद्यर्च्यत पश्चाद्भूमिमतो पुरः तस्माद्न्या सर्वभूतः समृतं मृगराज्यं पशोस्ताश्चक्रे वायव्यानारण्या ग्राम्याश्च ये तस्माद्न्या सर्वभूतरिचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यजुस्तस्मादजायत तस्मात् सर्वा अजायन्त ये केचोभयादतः गावो हजग्निरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिकयस्य ये यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमोरोपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्
परन्यः कृतः ऊरो तदस्य यदवैश्यः पर्भ्याङ्गुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षपुंसि शृणोद्योः समवर्तत पद्भ्याङ्गो निर्दिशः श्रोत्रा तथा लोकान् अकल्पयन्न यत्पुरुषेण हविखा देवा जग्नमतन्वत वसन्तो स्यासीदाज्यं ग्रीक्मयमः शरद्भविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यद्यग्नन्तन्वाना अवध्नन् पुरुखं पशुं जग्नेन जग्नमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न देहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अर्भ्यः संवृतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभिदधरूपमेति तन्मर्तस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुखं महान्तमादित्यवर्णं तमसः परस्तात् तमेव विदित्वाति मृत्युमेति नान्यः पन्था विदते जनाय प्रजापतिश्चरति गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वा यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्न यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रीश्चते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनौ व्याप्तं मा इष्णन्निखाणा मुम्मयि खाण सर्वलोकं मयि खाण हरिः ॐ मा आसुः शिशानो वृषभो न भीमो घना घनः क्षोभणश्च ऋखणीनां संक्रन्दनो निमिष एकवीरः शतगुंसेना अजयसाकमिन्द्रः संक्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुष्यवनेन जिष्णुना तदिन्द्रेण जयस तत्सर्वं युधो नरैकुहस्तेन वृष्णा सैकुहस्तैः सनिखङ्गभिर्वसि सकुंसृष्टाच सयुध इन्द्रो गणेन सकुं सृष्टाच सोमपाबाहु सद्गुरधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहामित्राम् अपवादमानः प्रभञ्जन् सेनाः प्रवीणो युधा जयन्नस्माकमेध्यविता रथानां बलविज्ञायस्तवीरः प्रवीरः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिसत्वासहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिदं गोविदं वज्रबाहुं जयन्तमजमप्रमिणन्तमोजसा इमगुं सजातामनुवीरयध्वमिन्द्रगुं सखायो अनुसगुं रभध्वम् अभिगोत्राणि सहसा गाहमानो दयो वीरः सतमन्युरिन्द्रः दुष्यवनः पृतनाखाडयोऽस्माकं सेना अवतु प्रयसो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता पुंसर्ध उग्रह्म महामनसां भुवनस्य वानां घोखो देवानां जयतामुदस्तात् उद्धरिखयमघवन्नायुधान्युक्सत्वनां मामकानां मनागुंसि
पुत्रहन्वाजिनां वाजिनां निव्रतानां जयताञ्जन्तु घोखाः अस्माकमिन्द्रः समृते सुभजे कुस्माकं या इखवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मान् उदेवा भवता हवेखो अमेकाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्ये परेहि अभिप्रेहि निर्दहसु शोकैरन्धेनामित्रास्तमसा सचन्तां मा अवसृष्टा परापत सर्व्ये ब्रह्म सकुंसिते गच्छामित्रां प्रपद्यस्व मामेकां कञ्चनोचिकाः प्रेता जयता नर इन्द्रो वः शर्म यक्षतो ग्रावः सन्तु बाहवो नादृग्या यथा सत असौजासेना मरुतः परेखामयैति न ओजसा स्पथमाना ताङ्गोहत तमसा प्रव्रतेन जधामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराद्विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म यक्षतु विश्वाः शर्म यक्षतु मर्माणि ते वर्मणाक्षादयामि सोमस्वा राजामृतेनानुपस्थाम्म पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु हरिः ॐ मा विभ्राड्बृहद्विवतु सौम्यं मध्वायुतदजन्यवृहुतं मा वातयूतो यो अभिरक्षति मना प्रजाः पुभोगपुरुधा विराजति उद्यञ्जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं जेनापावकचक्षसा भुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि दैव्यावद्भर्यो आगतगो रथेन सूर्यध्वजा मध्वा यज्ञगो समञ्जाते तं प्रघ्नथायं वेन शिरं देवानां तं प्रघ्नथा पूर्वथा विश्वथे मथा ज्येष्ठतातिं वरहि खदगुंसर्विलं प्रतीचीनं मृजनन्तो हसे धुनिमासुञ्जयन्तमनुयासु वर्धसे अयं वेनश्चोदय कृष्णिगर्भा ज्योतिर्जरायुरजसो विमाने इममपार्गु सङ्गमे सूर्यस्य शिशुन्न विपरामतिभिर्हन्ति चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षको सूर्य आत्मा जगतस्य सुखस्य आन इडाभिर्विदधे सुषस्ति विश्वानरः सविता देव एतो अपि यथा युवानो मत्सधानो विश्वं जगदभिविद्वे मनीखा जगच्च वृत्रहन्नुदगा अभिसूर्य सर्वं तदिन्द्रते वसे तरणिर्विश्वदर्शतो ज्योतिष्कृतसि सूर्य विश्वमाभासि रोचनं तत्सूर्यस्य देवत्वं तन्महित्वा मध्याकर्तोर्विततगुं संजभार जदेदयुक्तहरितः सदसादात्रिवासस्तनुते शिमस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं गृणुते द्यो रूपस्ते अनन्तमन्युदृषदस्य पाजः कृष्णमन्युधरितः संभरन्ते वर्णाः असि सूर्यवर्णादित्यमः असि महस्ते सतो महिमा पनस्य तेऽदेव महा असि भक्षोग्रशवसमः असि सत्रादेव महा असि मह्नादेवानामसुजः पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसो निजाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरगुंहसः विवृता निरवद्यातः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उतयोः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो याति भुवनानि पश्यन्
हरिः ॐ नमस्ते रुद्रमन्यवहुतो दैखवे नमः बाहुव्यामुदते नमः जाते रुद्रशिवा तनोरघोरा पापकाशिनी तया न सन्वासन्तमया गिरिसन्ताभिचाकसीः जामि पुङ्गिरिसन्तास्ते विभक्सवे शिवाङ्गिरित्रतां कुरु माहि पुंसीः पुरुखं जगतः शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमि जगदयक्ष्मगुं सुमना असदा अर्यवोचदधिवक्ता प्रथमो दैव्योऽभिगत महिश्च सर्वाञ्जम्भयन् सर्वाश्च जातु धान्यो धराचिः पराशुभ असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चैनग्ो रुद्रा अभितो दिक्षु धृताः सहस्रशो वैखागुंहेग ईमहे असौजो वसर्पतिनीलग्रीवो विलोहितः उदैनङ्गोपा अदृशन्नदृशन्नुदहर्यः सदृशो मृडयाति नः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अथोजे अस्य सत्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो राज्ञोर्जामायाश्च ते हस्तैखवः पराता भगवो वपभिर्यन्धनोः कपर्दिनो विशल्यो बाणवा उत अनेसन्नस्य जा इथव आभुरस्य निखङ्गतिः जाते हेतिर्मे दुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा परिते धन्वनो हेतिरस्मान् गृह्णतु विश्वतः अथो जयिपुलिस्तवारे अस्मन्निधेहितम् अवतत्य धनुष्वगुं सहस्राक्षसते कुले निसिर्ज सल्याणां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय कृष्णवे उभाभ्यामुतते नमो बाहुर्यं तव धन्वने मानो महन्तमुतमानो अर्भकं मान उच्छन्तमुतमान उच्छितं मानो बधेः पितरं मोतमातरं मानः प्रियास्तन्वो रुदरीरिखः मानसोकेतनये मान आयुकिमानो गोकुमानो अश्वे कुरीरिखः मानो वीरानुद्रभामिनो बधीरिहमन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सकपिञ्जराय विकीर्मते पदीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बब्लुसाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय ततायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिन आभ्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभाय स्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इकुधिमते तस्कराणां पतये नमो नमः श्रीकायभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये
पतये नमः नम उष्णीकिणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयक्षभ्यो सद्भ्यश्च वो नमो नमो विसृजभ्यो विजद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नम आभ्याधिनीभ्यो विवियन्तेभ्यश्च वो नमो नम उग्रणाधिस्त्रिगुंहतेभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृसेभ्यो गृसपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः छत्रभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः स्वनिभ्यो मृगायुभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सदाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेरुष्टमाय च भूमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्गीयसे च नमो वृद्धाय च सवृद्धे च नमो ज्ञाय च प्रथमाय च नम आशवे च जिराय च नमः शीघ्राय च शिभ्याय च नम ऊर्म्याय च वसन्याय च नमो नादेयाय च द्विप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भ्याय च नमो जघन्याय च बुध्न्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसन्याय च नम उर्वर्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आसुखेणाय च सुरथाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुयाय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे च खुधिमते च नमस्तीक्ष्णे खवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वेद्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ष्याय च वर्ष्याय च नमो वात्याय च रेत्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च पशुपतये च नम उग्राय च भीमाय च नमो ग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः सख्याय च फेन्याय च नमः शिरत्याय च प्रवाह्याय च नमः किपुंशिलाय च क्षयणाय च नमः कपर्दिने च
पुलस्ताये च नम हिरण्याय च प्रपत्याय च नमो गृजाय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेक्ष्याय च नमः काट्याय च गह्वरेष्ठाय च नमः शुक्याय च हरित्याय च नमः पार्गुंसव्याय च रजस्याय च नमो लोप्याय चोलव्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरमाणाय च विघ्नते च नमः आखिदते च प्रथिदते च नमः इगुकृभ्यो धनुष्कृभ्यश्च वो नमो नमो वाहकीकेभ्यो देवानागुहृदयेभ्यो नमो विचिन्वच्चेभ्यो नमो विच्छिन्नद्गेभ्यो नमः आनिर्हयेभ्यः त्रापे अन्धसस्पते दरिद्रनीललोहित आसाम्रजानां मेघां वसूनां भेर्मारोन्मोचनः किञ्चन ममत इमा रुद्राय तपसे कपर्दिने क्षयवीराय प्रभरामहे मदीः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवा तनोः शिवा विश्वाः भेखजी शिवा रुद्रस्य भेखजी तया नो मृडजीवसे परिणो रुद्रस्य हेतृभृणक्तु परिमेघस्य दुर्मतिरघायोः अवस्थिरामघवद्भ्यस्तनुपमेवस्तोकायतनयाय मृडमेणुष्टमशिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतिं वसान आचर पिनाकं गृहदागहि विकेन्द्रविलोहित नमस्ते अस्तु भगवः चास्ते सहस्रगुं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असङ्ख्याता सहस्राणि ये रुद्रा अधिभूम्यां माते खाकुसहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधिते खाकुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठादिवको रुद्रा उपसृताः ते खाकुसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः ते खाकुसहस्रयोजने वधन्वानि तन्मसि ये वृक्षे कुशकविञ्जरा नीलग्रीवा विलोहिताः ते खाकुसहस्रयोजने वधन्वानि तन्मसि ये भूतानामधिपतयो विशिखासः कपर्दिनः ते खाकुसहस्रयोजने वधन्वानि तन्मसि ये पथां पथिरक्षय कैलवृता आयुर्युधः ते खाकुसहस्रयोजने वधन्वानि तन्मसि ये तीर्थानि प्रचरन्ति श्रिताहस्तानि खङ्गिणः ते खाकुसहस्रयोजने वधन्वानि तन्मसि येने खुबि विहन्ति पात्रे खुबिबतो जनान्ना ते खाकुसहस्रयोजने वधन्वानि तन्मसि जएतावन्तस्य भूयागुंसस्य दिशो रुद्रावितस्थिरे ते खाकुसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिवि ये खाम्बरिखविखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रदेचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते यन्दिग्मो यश्च नो द्वेष्टितमे काञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे ये खाम्बादरिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते यन्दिग्मो यश्च नो द्वेष्टितमे काञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो ये पृथिव्यां मेघामन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मृडयन्तु ते यन्दिग्मो यश्च नो द्वेष्टितमे काञ्जम्भे दद्मः हरिः ओम् वयगुंसो
मदते तव मनस्तनो भुविभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्रशाम्बिकया तञ्जुखसुरसाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमदे मह्यवदेवं त्र्यम्बकम् यथा नो वशस्कर्यथानः श्रेयसस्कर्यथानो व्यवसाय यात भेखजमसि भेखजङ्गमे स्वाय पुरुखाय भेखजं मा सुखं मेघाय मेघ्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रा वसन्तेन परो मूजवतोति अवतत्य धन्वा पिनाकावसः कृतिवासा अहिर्गुंसन्नः शिवोति त्रायुखं यमदग्नेः कश्यपस्य त्रायुखं जद्देवे कुत्रायुखं तन्नो अस्तु त्रायुखं शिवो नामाशिष्वधितिस्ते पिता नमस्ते अस्तु मामाहि पुंसीः निवर्तयाम्यायुखेनाध्याय प्रजननाय राय स्वोखाय सुप्रजास्त्वाय सुवीर्याय हरिः ॐ मा उग्रस्य भीमश्च भान्तश्च धुनिश्च सहस्रमास्याविवाच विक्षिपः स्वाहा अग्निकुं हृदयेनाशनिकुं हृदयाग्रेण पशुपतिर्नहृदयेन भवन् यज्ञा सर्वं मतस्नाभ्यामीशानं मन्युना महादेवमन्तः परिसव्येनोग्रं देवं वनिष्ठुना वसिष्ठहनुः सिंहेनिकोश्याभ्यां मा उग्रं लोहितेन मित्रगुं सौभृतेन रुद्रं दौर्भृतेनेन्द्रं प्रकीर्तेन मरुतो बलेन साध्यां प्रमुदा भवस्य कण्ठगो रुद्रस्यान्तः पार्श्व्यां महादेवस्य चक्रस्य वनिष्ठो पशुपतेः पुरी तत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नावभ्यः स्वाहा स्नावभ्यः स्वाहा सव्यः स्वाहा सव्यः स्वाहा मज्जभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा आयवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संयासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा धर्माय स्वाहा निकृत्यै स्वाहा प्रायश्चित्यै स्वाहा भेखजाय स्वाहा जमाय स्वाहा जलाय स्वाहा यमणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यः स्वाहा हरिः ॐ मा वाजस्य मे प्रसवस्य मे प्रयतिश्च मे प्रसिद्धिश्च मे भीतिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वस्य मे जग्नेन कल्पन्तां मा प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च म आधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे जग्नेन कल्पन्तां मा ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अङ्गानि च मे स्थीनि च मे परोगुंफि च मे शरीराणि च म आयुश्च मे जरा च मे जग्नेन कल्पन्तां मा ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मस्य मे भस्य
मे जेमा च मे महिमा च मे वरिमा च मे बरिमा च मे ब्रहिमा च मे ब्राहिमा च मे वृद्धं च मे वृद्धिश्च मे जग्नेन कल्पन्तां मा सत्यं च मे श्रद्धा च मे जगश्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे सूक्तं च मे सुकृतं च मे जग्नेन कल्पन्तां मा ऋतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जनेन कल्पन्तां मा ऋतं च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे शोश्च मे प्रसूश्च मे क्षीरं च मे लयश्च मे जग्नेन कल्पन्तां मा सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वशीयश्च मे यशश्च मे जग्नेन कल्पन्तां मा ऊर्च मे सोनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सखिश्च मे सपीतिश्च मे कृतिश्च मे वृष्टिश्च मे जैत्रं च महोद्भिर्यं च मे जग्नेन कल्पन्तां मा रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे चितं च मे नं च मे क्षुच्च मे जग्नेन कल्पन्तां मा वित्तं च मे वेद्यं च मे भूतं च मे भविष्य च मे सुखं च मे सुपर्यं च मरिद्धं च मरिद्धिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे जग्नेन कल्पन्तां मा व्रीहयश्च मे जवाश्च मे माघाश्च मे तिलाश्च मे मुद्राश्च मे खल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जग्नेन कल्पन्तां मा अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे शीशं च मे त्रपु च मे जग्नेन कल्पन्तां मा अग्निश्च म आपश्च मे वीरुतश्च म ओखधयश्च मे कृष्णपश्याश्च मे कृष्णपश्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जग्नेन कल्पन्तां मा वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे खश्च म एमश्च म इत्या च मे गतिश्च मे जग्नेन कल्पन्तां मा अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जग्नेन कल्पन्तां मा मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे तुष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जग्नेन कल्पन्तां मा पृथिवी च म इन्द्रश्च मे तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जग्नेन कल्पन्तां मा अग्निश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च म उपाकुंसश्च मे तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रा वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जग्नेन कल्पन्तां मा आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुवतीयाश्च मे निष्केवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पाग्निवतश्च मे हारियोजनश्च मे जग्नेन कल्पन्तां मा सृचश्च मे चमसश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिकवणे च मे पूतवृच्च म आधवनीयश्च मे वेदिश्च मे बर्हिश्च मे अभृतश्च मे स्वगाकारश्च मे जग्नेन कल्पन्तां मा अग्निश्च मे धर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे गुलयः सक्वरयो दिशश्च मे जग्नेन कल्पन्तां मा कृतं च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वश्चे बृहदधन्तरे च मे जग्नेन कल्पन्तां
कल्पन्तम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च म एकत्रिंशश्च म एकत्रिंशश्च मे त्रयस्त्रिंशश्च मे जग्नेन कल्पन्तम् चतुस्रश्च मे ष्टौ च मे ष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे षौच मे षौच मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चत्वारिंशच्च मे जग्नेन कल्पन्तम् त्रयश्च मे त्रयीच मे द्वितीयवाच्च मे द्वितीयौहि च मे पञ्चाविश्च मे पञ्चावीच मे त्रिवशश्च मे त्रिवशाच्च मे तुर्जवाच्च मे तुर्जौहि च मे जग्नेन कल्पन्तम् पष्टवाच्च मे पष्टौहि च म उच्छा च मे वसा च मणिखवश्च मे देहश्च मे निर्वांश्च मे धेनुश्च मे जग्नेन कल्पन्तम् वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहा हर्पतये स्वाहा ते मुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिन अन्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्ते मित्राय जन्तासि जमन ऊर्जयित्वा पृष्ठयित्वा प्रजानां त्वाधिपत्याय आयुर्जग्नेन कल्पतां प्राणो जग्नेन कल्पतां चक्षुर्जग्नेन कल्पतां श्रोत्रं जग्नेन कल्पतां वाक्जग्नेन कल्पतां मनो जग्नेन कल्पतां आत्मा जग्नेन कल्पतां ब्रह्मा जग्नेन कल्पतां ज्योतिर्जग्नेन कल्पतां पुष्पजग्नेन कल्पतां पृष्ठं जग्नेन कल्पतां जग्नो जग्नेन कल्पतां सोमश्च यजुश्च ऋक्षसा सामश्च बृहतरथन्तरं च सर्वेवा अकन्मामृता अभूम प्रजापतेः प्रजा अभूम विश्वाहा वाचं प्रपद्ये मनोजजुः प्रपद्ये श्यामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे चित्रं चक्षुषो हृदयस्य मनसो भाति त्रयं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जगपतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अयानचित्र आभुवधूते सदा वृधः सखा कया सतिष्ठया वृता कस्वा सत्यो मदानां मकुंहिष्ठो मत्सदन्धसः दृढाचिदारुजे वसो अभिगुणः सखीनामविता चरित्रीणां सतं भवास्यूतिभिः कया त्वन्न ऊत्याभिप्रमन्दसे बृहन्न कया स्तोतृभ्य आभर इन्द्रो विश्वस्य राजति सन्नो अस्तु द्विपदे सञ्चतुर्पदे सन्नो मित्रः शंवरुणः सन्नो भवत्वर्जमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतागु सन्नस्तवतु सूर्यः सन्नः कनिकृतदेवः पर्जन्यो अभिवर्षतु अहानि सम्भवन्तु नः सको रात्रिः प्रतिधीयतां सन्न इन्द्राग्नि भवतामहोभिः सन्न इन्द्रा वरुणा रातव्या सन्न इन्द्रा पूषणा वाजसातौ समिन्द्रा
सोमा सुविताय संयोः सन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरविस्रवन्तु नः स्योना पृथिविनो भवानिक्षरा निवेशने यच्छानः शर्मस्प्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमामभोजशक्षयाय जन्मत आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते दृगुं हमामित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तं मा मित्रस्य हञ्चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते दृगुं हमा जोक्ते सन्द्रशिजिभ्या संयोक्ते सन्द्रशिजिभ्या सम्मा नमस्ते हरसे शोचिखे नमस्ते अस्मचिखे अन्यास्ते अस्मत्तपन्तु हेतयः पावको अस्मभ्यगो शिवो भव नमस्ते अस्तु विदुते नमस्ते स्तनैनवे नमस्ते भगवन्यस्तु यतः स्वाहा समीहसि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रिया न आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु योऽस्मान् वेष्टिजं च वयं कृत्मः तच्चक्षुर्देवहितं पुरस्ता शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगो शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतातो हरिः ॐ स्वस्ति न इन्द्रो वृषद्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओषधि कुपयो दिव्यन्तरिक्षे पयोधाः पयस्पतिः प्रदिशः सन्तु मह्यं मा विष्णोरराटमसि विष्णोः स्रप्रेष्ठो विष्णोः स्योरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दिव्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो शिवो नामा शिवहिते पिता नमस्ते अस्तु मामाहि पुंसीः निवर्तयाम्यायुगेनाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय विश्वानि देव सवितर्दुरितानि पराशुभ यद्भद्रं तन्न आशुभ द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि सर्वेषां वायि कविदानां पुंसो यस्सां सर्वेषां
नमेतद्वेदानाकुम्रसेनाभिषिञ्चति ॐ शान्तिः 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 शान्तिर्भवतु।